वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दिकं स्वागतं व्याहरामि। अद्य सर्वतन्त्रस्वतन्त्रस्य वैयाकरणमूर्धन्यस्य भट्टोजीदीक्षितस्य वैयाकरणमतोन्मज्जन नामिककारिका ग्रन्थस्य व्याख्यानभूते कौण्डभट्टविरचिते भूषणसारे मुख्यान् अंशान् इदानीं प्रस्तौमि। समासशक्तिप्रकरणे का नाम समुदायशक्तिः, तस्या एव विशिष्टशक्तिरिति व्यवहारः, सा च समुदायशक्तिः कृत्तद्धित सनाद्यन्ता एकशेषाः पंचवृत्तयः इति रीत्या वृत्तिपञ्चके समुदायशक्तेः स्वरूपम् अनन्तरं कृद्वृत्तिस्वरूपम् एवं तद्धितवृत्तौ समर्थपदविधिः इति सूत्रस्य प्रवृत्तिः कथं वर्तते, एवमेव वृत्तिपञ्चके समासवृत्तौ समर्थसूत्रस्य प्रवृत्तिः समासस्य स्वरूपम् इत्यादिकं तदैव सनाद्यन्ता धातुवृत्तिः इति सन्नुक्य चुक्युङु इत्यादि प्रत्ययान्तेषु समर्थसूत्रस्य प्रवृत्तिः कथं वर्तते, तत्र पदविधित्वम् अस्ति वा न वा, किं वा प्रमाणम् इत्यादिकम् अन्ततः एकशेषवृत्तौ प्रमाणं तस्य स्वरूपं तत्र समर्थसूत्रस्य प्रवृत्तिः कथं वा वर्तते इत्येवं रीत्या मुख्यान् अंशान् अस्मिन् प्रकरणे प्रस्तौमि। प्रथमतः समुदायशक्तिः। समासे खलु भिन्नैव शक्तिः पङ्कजशब्दवत् इत्युक्तम्। समासादिवृत्तौ अवयवार्थातिरिक्ततया समुदायशक्तिः स्वीकार्या यथा पङ्कजशब्दे। तत्र समुदायशक्तिः सर्वैः स्वीकृता एव। पङ्कशब्दे उपपदे जनीप्रादुर्भावे इत्यस्मात् धातोः ढप्रत्यये टिलोपे पङ्कजमिति भवति। अत्र पङ्के जाति इति व्युत्पत्त्या नाम अवयवशक्त्या पङ्कजनिकर्तृत्वेन रूपेण उपस्थितावपि पङ्कत्वेन रूपेण उपस्थितिर्न सिद्ध्यति। तदर्थं पुनः अवयवशक्त्या पङ्कजनिकर्तृत्वेन रूपेण उपस्थितावपि पद्मत्वेन रूपेण उपस्थितिर्न सिद्ध्यति इति। तदर्थं विशिष्टशक्तिरङ्गीकृता सर्वैः दार्शनिकैः। यतोहि पद्मत्वावच्छिन्ने शक्तिं विना तेन रूपेण उपस्थितिः नैव सम्भवति। तद्धर्मप्रकारक उपस्थितिं प्रति तद्धर्मावच्छिन्नशक्तिज्ञानं हेतुः। अतः पद्मत्वेन उपस्थितिः रूढशक्तिराश्रिता सर्वैः दार्शनिकैः। एवं रूढस्वीकारे पद्मत्वविशिष्टप्रतीतिरेव मानम्। यद्यपि रूढस्वीकारेपि उद्भिदपदेन यदा वृक्षादेः प्रतीतिः प्रसिद्धा तथा क्लुप्त अवयवशक्त्या पङ्कजनिकर्तृत्वेन पङ्के जातं कुमुदमपि बोध्यते एव।
तथापि यत्र योगरूढिभ्याम् एकार्थबोधः तत्र केवल यौगिकार्थबोधः रूढ्यर्थप्रतिबन्धक एव। पुनः तथापि यत्र योगरूढिभ्याम् एकार्थबोधः तत्र केवल यौगिकार्थबोधः रूढ्यर्थप्रतिबन्धकः योगाद्रूढेर्बलीयस्त्वात्। पुनः यत्र योगरूढिभ्याम् एकार्थबोधः न तत्र केवल यौगिकार्थबोधः रूढ्यर्थः प्रतिबन्धक एव योगाद्रूढेर्बलीयस्त्वात्। अतः सत्यपि अवयवार्थबोधे न कुमुदादिबोधः किन्तु विशिष्टशक्त्या पद्ममेव बोध्यते। अतः पंकजाधिपते रूढ्यर्थबोधनाय यथा समुदायशक्तिरावश्यकी तथैव चित्रगुरु इत्यादौ चित्राभिन्नगो सम्बन्धी इत्यवयवशक्त्या उपस्थितावपि स्वामित्वेन रूपेण अन्यपदार्थस्य उपस्थित्यर्थं समुदायशक्तिः आवश्यकी। वृत्तिपञ्चके समुदायशक्तिः वृत्तिपञ्चके समुदायशक्तेराश्रयणे मानव समर्थपदविदरिति सूत्रम्। अतएव कारिकायां समासे खलु भिन्नैव शक्तिः इत्युक्तम्। पदमुद्दिश्य यो विधीयते समासादिः स समर्थः नाम एकीभूतार्धबोधक शब्दाश्रितः इत्यर्थः। एवञ्च विग्रहवाक्यार्थाभिधाने शक्तः सन् साधुरिति समर्थसूत्रात् तु लभ्यते। विशेषेण गृह्यते ज्ञायते अनेन पुरुषार्थमिति विग्रहः यद् विशेषणमिति यावत्। अतः समासपदं वृत्तिमात्र उपरक्षकम्। पदोद्देश्यक विधित्वञ्च कृतद्धित समास एकशेष स्तनाद्यन्त धातुरूपासु पंचस्वपि अविशेषेण अक्षतमेव। समुदायस्यैव वृत्त्याश्रयत्वात्। वृत्तिर्नाम एकार्थीभावः। तादृश वृत्त्याश्रयत्वेन कृतन्तस्यापि वृत्तित्वव्यवहारः वृत्तिवृत्तिमतोरभेदोपचारात्। कृद्वृत्तिविषये कृतु इत्यस्य कृदन्तम् इत्यर्थः। समुदायस्यैव वृत्त्याश्रयत्वात्। कृत्प्रत्ययः समर्थादेव उत्पद्यते। लोकसिद्धस्य एकार्धीभावस्य प्रकृतिभागे कल्पनं कृत्वा तादृशसमर्थात् कृत्प्रत्ययः कर्तव्यः। कृद्विधायकसूत्रेषु नाम कर्मण्यणु प्रियवशे वदक्कचु करणे यजः इत्यादिषु समर्थपदविदरिति समर्थपदोपस्थापक परिभाषया समर्थपदम् उपतिष्ठते। तस्य उद्दिष्टेन धातुना सम्बन्धात् भाविप्रत्ययार्थान्तर्भावेण धातुभागे एकार्धीभावः कल्पनीयः। अत्र च ननु च गम्यते तत्र सामर्थ्यं कुम्भकारो न कारयति इति महाभाष्यं प्रमाणम्। सत्यं गम्यते उत्पन्ने हि प्रत्यये स एव तावत् समर्थात् उत्पाद्यः इति समाधानपरभाष्यं प्रमाणम्। अत्र उद्देश्यविधेययोः धातुप्रत्यययोः एकार्धीभावयोग्यता सत्वात् धातुः समर्थो भवति। तस्माच्च अण्प्रत्ययः भवति। इत्येवं रीत्या कर्मण्यणु इत्यादि सूत्राणाम् अर्थः सिद्ध्यति। प्रत्ययोत्पत्त्यनन्तरं प्रकृतिनिष्ठ एकार्थीभावः प्रत्ययान्ते विश्राम्यति। यद्यपि साक्षात् पदोद्देश्यके समासतद्धिदादावेव समर्थपरिभाषा प्रवर्तते न तु कर्मण्यणु इत्यादौ।
अत्र हि साक्षादुद्देश्ययोः धातुः न स पदं किञ्च धातोः अण्भवति कर्म च उपपदसंज्ञकं भवति इति कर्मण्यणु इत्यस्य अर्थात् तु संयोगशिष्टन्यायेन तत्र च सति प्रत्यये इति न तदुद्देश्यकः प्रत्ययविधिः उपपदसंज्ञायाः पदोद्देश्यकत्वेपि तत्र एकार्धीभावसामर्थ्यस्य वक्तुं नैव शक्यते कुतः द्वितीयस्य भावात् तु न एकार्धीभावस्य प्रवृत्तिः तथापि उपपदम् इति महासंज्ञाकरणं तत्रोपपदं सप्तमी स्तुम् इत्युपपदसंज्ञासूत्रे तत्र ग्रहणञ्च प्रत्ययस्य पदाश्रयत्वे सति समर्थपरिभाषा प्रवृत्त्यर्थमेव इति यथा कथञ्चित् पदसम्बन्धविधित्वेन तत्र ग्रहणात् कृदन्तेपि पदविधित्वम् अक्षतमेव अतः पदविधिसहचरितोऽपि पदविधिशब्देन गृह्यते तस्मात् कर्मण्यणु इत्यादेन विहितानां पदविधित्वात् तत्सूत्र अनुवृत्त धातुपदसम्बन्धस्य नूल्तृचौ क्विप्च इत्यादीनामपि सत्वात् समर्थसूत्रे पदविधिशब्देन पदविधिसहचरितस्यापि ग्रहणं सिद्ध्यति पाचकी इत्यादि निरुपपदकृत्सु एकार्धीभावाङ्गीकारे पाचकी इत्यादि निरुपपदकृत्सु एकार्धीभावाङ्गीकारे पाचकी इत्यादीनां क्रियाकारकभावसम्बन्धप्रवृत्तिनिमित्तव्यवहार एव तत्र प्रमाणम् एवं निरुपपदकृत्सु समर्थपरिभाषा प्रवृत्तेः आदिः यः पाकः तत्कर्ता इति व्यापारार्णविवक्षायाम् आदिः पचति इतिवत् आदिः पाचकः इति वृत्यभाव एव प्रयोजनम् लिड् वृत्रः अंशभाग् इत्यादि सर्वलोपिक्विबन्धात् जन्तेषु लिहु क्विपु इत्यलौकिकविग्रहवाक्यावस्थायामेव यकार्धीभावस्य प्रवृत्तिः प्रवेशः क्विबादिलोपानन्तरम् अलौकिके वाक्ये कल्पित यकार्धीभावः लुप्तप्रत्ययान्ते आरोप्यते एवं रीत्या सर्वत्र कृद्विधायकसूत्रेषु समर्थपरिभाषा बलात् समर्थपरिभाषया समर्थपदम् उपतिष्ठति इति कृदन्तस्यापि वृत्तित्वं पदविधित्वं सिद्ध्यत्येव इदानीं तद्धितवृत्तौ समर्थसूत्रस्य प्रवृत्तिः तद्धिताः इत्यधिकृत्य तद्धितप्रत्ययाः भगवता पाणिन्याचार्येण उपदिष्टाः आपञ्चमपरिसमाप्तेरधिकाराः एते ज्ञाप्रातिपदिकादिसूत्रेण प्रातिपदिकाद्विहिताः अतः सर्वे च तद्धिताः प्रातिपदिकादयः प्रवर्तन्ते तद्धितशब्दविषये तेभ्यः प्रयोगेभ्यः हिताः प्रियाः तद्धिताः इति अन्वर्थसंज्ञा भाष्यकारेण उक्तं सिद्धे शब्दार्थसम्बन्धे लोकतोऽर्थप्रयुक्ते शास्त्रेण धर्मनियमः यथा लौकिकवैदिकेषु इत्येवं वार्तिकं वर्तते तत्र लोकेषु वेदेषु इत्युच्यमाने लौकिकवैदिकेति प्रियद्धिता दाक्षिणात्याः इत्युक्तं भगवता कात्यायनमुद्दिश्य अतः तेभ्यः प्रयोगेभ्यः हिताः प्रियाः तद्धिताः इति अनर्थसंज्ञा वक्तुं शक्यते अत्र तु तद्धितपदं
तद्धित विशिष्टपरं समर्थादेव तद्धितोत्पत्तिरिति स्वसिद्धान्तमनुसृत्य औपगवादौ समुदाये एव एकार्थिभाव व्यवहारः। दाशरथिः गार्ग्यः इत्यादौ दशरथः गर्गा इत्यादीनां प्रातिपदिकत्वेपि दशरथाङ्गस् गर्गाङ्गस् इत्यादि समुदायानां सुबन्धत्वम् अस्ति एव। तथा सुबन्धादेव तद्धितोत्पत्तिः। अत्रापि दशरथाङ्गस् गर्गाङ्गस् इत्यादिषु भाविप्रत्यान्तार्भावेण एकार्थिभावः आरोप्यते। ततः समर्थातु प्रत्ययोत्पत्त्यनन्तरं प्रकृतिविशिष्ट एकार्थिभावः प्रकृतिप्रत्यय समुदाये विश्राम्यति। तेन विशिष्टस्य अर्थवत्वं सिद्ध्यति। किञ्च येषां शब्दानाम् एकार्थिभावः कल्पनीयः तेषामेव शब्दानां लोके पृथगर्थोपस्थापकत्वेन द्रष्टव्यम् इति नियमो नास्ति। तदर्थबोधकशब्दान्तरैरपि पृथगर्थोपस्थापकत्वेन लोके तथा भवितव्यम्। यथा दशरथस्य अपत्यं दाशरथिः, वसिष्ठेन दुष्टो सामा वासिष्ठः, वेतनेन जीवति वैतनिकः इत्यादौ प्रत्ययार्थाः अपत्यं दृष्टो जीवति इत्यादि शब्दैः अभिधीयन्ते। तस्यापत्यम् इत्यादौ समर्थपरिभाषया समर्थपदं समर्थानां प्रथमाद्वादिसूत्रं च उपतिष्ठते। समर्थानाम् इति सूत्रे वाग्रहणं समर्थविशेषणमेव। यथा लौकिकविग्रहः यत्र लौकिकविग्रहः स च अनित्यतद्धितः। यथा दशरथस्य अपत्यं दाशरथिः, उपगौरपत्यम् औपगौरमित्यादौ। नित्यतद्धितेषु नित्यसमासेष्विव न लौकिकविग्रहः। अलौकिकविग्रहस्तु तद्धितोत्पत्त्यर्थम् उभयत्र वर्तते। समर्थानां प्रथमाद्वा इति सूत्रस्थवाग्रहणेन एकार्थिभावस्य वैकल्पिकत्वबोधनात् एकार्थिभावसत्त्वे दाशरथिरिति वृत्तिः, एकार्थिभाव अभावपक्षे दशरथस्य अपत्यमिति वाक्यं च सिद्ध्यति। एवं वृत्ति वैकल्पिकत्वेन उभयमपि सिद्ध्यति। तदर्थमेव विभाषा इति सूत्रं ग्रथितं सूत्रकारेण। एवं रीत्या तद्धितप्रत्ययेषु विचित्रा गतिः मुनिभिर्प्रदर्शिता। अत्र सर्वत्रापि एकार्थिभावः आवश्यकः। तस्मात् समर्थपरिभाषया समर्थादेव तद्धितो भवति। अतएव उपगौरपत्यम् औपगवमितिवत् रुद्धस्य उपगौरपत्यम् इत्यत्र दशरथस्य अपत्यं दाशरथितिवत् वृद्धस्य दशरथस्य अपत्यम् इत्यर्थे च सविशेषणत्वेन एकार्थिभावाभावात् न तत्र तद्धितवृत्तेः प्रवृत्तिः। अनन्तरं समासवृत्तिः। पृथगर्थबोधकशब्दानाम् एकार्थबोधकत्वम् एकार्थिभावः इति सामर्थ्यलक्षणं। राजपुरुषः, पीताम्बरः, नीलोत्पलमित्यादौ समासवृत्तिः प्रवर्तते। पदविधित्वेन पृथगर्थबोधकशब्दानाम् एकार्थबोधकत्वमिति लक्षणलक्षितः एकार्थिभावः तत्र अस्ति इति कृत्वा समासवृत्तिः तत्र प्रवर्तते। तत्र समुदाये विशिष्टशक्तिस्वीकारात् सविशेषणानां वृत्तिर्न इति वार्तिकं प्रवर्तते। द्वितीयाध्याये प्रथमपदे विभाषा इति सूत्रमस्ति। तस्मिन्नेव अधिकारे
पारे मध्ये षष्ट्यावा इति सूत्रे विकल्पबोधकं वाग्ग्रहणमपि वर्तते। तथैव द्वितीयतृतीयचतुर्थतुर्याण्यन्यतरस्याम् इति सूत्रे पुनः विकल्पबोधक अन्यतरस्यां ग्रहणं वर्तते। यथा तृतीयाप्रभृतीन्यतरस्याम् इति सूत्रे विकल्पार्थक अन्यतरस्यां ग्रहणं च तथा वर्तते। एवम् अस्मिन्नेव अधिकारे न निर्धारणे इत्युपक्रम्य सप्तनिषेधसूत्राणि प्रदर्शयामास सूत्रकारः। समासः एकार्धीभावमूलकः, विभाषा इति सूत्रो समर्थसूत्रबोध्यस्य एकार्धीभावस्य वैकल्पिकत्वं बोधयति। तेन राज्यपुरुषः इति वाक्यं च प्रयोगार्हमेव भवति। एवं द्वितीयाश्रिते इत्यादिसूत्रस्य द्वितीयान्तं सुबन्तं शिजादिप्रकृतिकसुबन्तैः सह उच्चार्यमाणं वा समर्थं भवति, समर्थं च समाससंज्ञकं भवति इति तत्सूत्रार्थः सम्पद्यते। विभाषाग्रहणम् अलौकिकविग्रहावस्थायां कल्पित एकार्धीभावस्य वैकल्पिकत्वबोधनेन वृत्यभावपक्षे कृष्णौ स्थितः इति वाक्यञ्च लोके प्रयोगार्हं भवति। अव्ययं विभक्ति समीप समृद्धि वृद्ध्यर्थाभावाच्चय संप्रति शब्दप्रादुर्भाव पश्चाद्यथानुपूर्य योगपज्य सादृश्य संपत्ति साकल्यान्तवचनेषु यथा सादृश्ये यावदवधारणे सुप्रतिना मात्रार्थे अष्टशलाका संख्या परिणा इति पंचसूत्रेषु विभाषाधिकारस्य संबंधः नास्ति। यतोहि विभाषा इति सूत्रात् पूर्वमेव एतानि सूत्राणि भगवता पाणिनिना कारि। अतः विभाषाधिकारस्य ततः पूर्वपठितैः सूत्रैः सम्बन्धो नास्ति, किन्तु ततः पश्चात् पठितैः सः सम्बन्धः। अतएव द्वितीयाश्रितातीत इत्यादि सूत्रबोधित समासेषु एकार्धीभावस्य वैकल्पिकत्वं सिद्ध्यतीति राजपुरुषः राज्यपुरुषः कृष्णश्रितः कृष्णोश्रितः पीतम् अम्बरं यस्य सः पीताम्बरः इत्येवं रूपेण समस्त असमस्त प्रयोगाः सिद्ध्यन्ति। एवं पारे मध्ये षष्ट्या वा अत्रापि सुप् सहसुप विभाषा अवीभावः प्राक्समासः इत्यादयः अनुवर्तन्ते। अत्रापि विभाषाग्रहणं समर्थविशेषमेव। तेन एकार्धीभावस्य वैकल्पिकत्वं सिद्ध्यति। सूत्रस्थ वाग्ग्रहणं तु एकार्धीभावपक्षे अवीभावस्य वैकल्पिकत्वं बोधयति, न तु एकार्धीभावस्य। तेन अवीभावसमास अभावपक्षे एकार्धीभावस्य सत्वात् तु तम् आदाय षष्ठी इति सूत्रेण षष्ठीसमासः प्रवर्तते एव। एवं रीत्या एकार्धीभावपक्षे समासद्वयं व्यपेक्षायाम् एकं वाक्यं च सिद्ध्यति। अवीभावपक्षे एकार्धीभावस्य सत्वात् तु पारेगङ्गं, तथैव षष्ठीसमासेऽपि पारेगङ्गम्। एकार्धीभाव अभावपक्षे नाम व्यपेक्षायां गङ्गायाः पारौ इति वाक्यं च सिद्ध्यति। एवञ्च पारमध्यप्रकृतिकं सुबन्तं षष्ठ्यन्तेन सह उच्चार्यमाणं विभाषया समर्थं भवति। समर्थं च प्राक् समाससंज्ञकं स तु अवीभावसंज्ञं भवति इति
सूत्रार्थः सिद्ध्यति एवं अन्यत्रापि योजनीयं। सनाद्यन्त धातुवृत्तिः सन् क्यच् खाम्यच् क्यङ् क्यप् क्विप् निच् यङ् यक् आया इयङ् निङ् एते 12 संख्याकाः प्रत्ययाः सनादयः। सनादिप्रत्ययान्तानां क्रियावाचित्वेपि भ्वादिगणपरितत्वाभावेन भूवादयो धातवः सूत्रेण धातुसंज्ञायाः अप्राप्तौ सनाद्यन्ता धातवः सूत्रेण पुनः धातुसंज्ञा उपदिष्टा। तेन सनाद्यन्ता तु लडादयः प्रवर्तन्ते तथा कृत्प्रत्ययाश्च प्रवर्तन्ते। अतएव मीमांसकः जगमिषुः पुत्रकाम्या वरीवर्ती विस्मावयते इत्यादि सुबन्ताः तेगन्ताश्च सिद्ध्यन्ति। सुबन्तात् सनादिप्रवृत्तौ शुभधातुरिति प्रातिपदिकात् सनादिप्रवृत्तौ नामधातुरिति च व्यवहारः। संस्कृतभाषायामेव एतादृश प्रयोगवैलक्षण्यं वर्तते। सर्वमिदम् उपदिष्टं भगवता पाणिन्याचार्येण। सन् प्रत्ययः अनन्तरं किजातिप्रत्ययाः धातोक्रमणसमानकर्तृकादिच्छायां वा सूत्रेण धातुसामान्यात् तु इच्छार्थे सन्विहितः। इच्छायाः श्रुतत्वात् तु तां प्रत्येव कर्मत्वं तत्र समानकर्तृकत्वं च विवक्षितम्। यथा पठितुम् इच्छति पिपठिष्यति, गन्तुम् इच्छति जगमिष्यति इत्यादयः। एतत् सूत्रस्य इच्छावद्सम्बन्धस्य सुपात्मनः किचु इति सूत्रे सत्वात् पदविधिचारितत्वात् सनोपपदविधित्वेन सम्बद्धपरिभाषा अत्रापि प्रवर्तते। अलौकिकविग्रहावस्थायां भाविप्रत्ययार्थान्तर्भावेण धातौ एकार्थिभावः आरोप्यते। जगमिषति इत्यादौ कर्मत्व समानकर्तृकत्व उभयसम्बन्धेन गमनविशिष्ट इच्छायां शक्तः ततः समर्थात् प्रत्ययोत्पत्त्यनन्तरं प्रकृतिनिष्ठ एकार्थिभावः प्रकृतिप्रत्ययसमुदाये विश्राम्यति। ततः विशिष्टस्य अर्धवत्वं सिद्ध्यति। सूत्रस्य वाग्ग्रहणं तु समासविशेषणं। तथा च इषिकर्मणा इषिणा समानकर्तृकः धातुः वा समर्थो भवति समर्थाच्च सन्भवति इति सूत्रार्थः सिद्ध्यति। अत्र एकार्थिभावाङ्गीकारादेव अत्यन्तं पठितुमिच्छति इत्यादौ वृत्तिं न प्रवर्तते सविशेषणत्वात्। ततः समर्थात् प्रत्ययोत्पत्त्यनन्तरं प्रकृतिनिष्ठ एकार्थिभावः प्रकृतिप्रत्ययसमुदाये विश्राम्यति। ततः विशिष्टस्य अर्धवत्वं सिद्ध्यति। सूत्रस्थवाग्रहणं तु समर्थविशेषणं। तथा च इषिकर्मणा इषिणा समानकर्तृकः धातुः वा समर्थो भवति समर्थाच्च सन्भवति इति सूत्रार्थः सिद्ध्यति। अत्र एकार्थिभावाङ्गीकारादेव अत्यन्तं पठितुमिच्छति इत्यादौ वृत्तिर्न प्रवर्तते सविशेषणत्वात्। पठितुमिच्छति इत्यर्थे पिपठिष्यति इति वृत्तिर्भवति, परन्तु अत्यन्तं पठितुमिच्छति इत्यर्थे एकार्थिभावाभावात् तु सविशेषणानां वृत्तिर्न इति निषेधस्य जागरूकत्वेन वृत्तिः न प्रवर्तते सविशेषणत्वेन। सन्नन्तस्य विग्रहप्रदर्शने कश्चन विशेषो वर्तते। लोके पिपठिष्यति जिगमिषति इत्यादीनां पठितुम् इच्छति गन्तुम् इच्छति इति तुमन्नन्तेन विग्रहः दृश्यते। यद्यपि पिपठिष्यति इत्यादौ पठनरूपधात्वर्थस्य
गमनरूपधात्वर्थस्य च प्रत्यय इच्छानिरूपितकर्मत्वं आवश्यकं तादृशकर्मबोधकल्युडन्तस्यैव पठनं गमनं इत्यादिभिः विग्रहप्रदर्शनं कर्तव्यं। तथा च पठनम् इच्छति, नहि पठितुम् इच्छति किन्तु पठनम् इच्छति, एवमेव गन्तुम् इच्छति इति न गमनम् इच्छति इति विग्रहस्वरूपं युक्तमित्यवगम्यते। तथापि वृत्तिविग्रहयोः समानार्थकत्व अनुरोधेन तुमन्तेनैव विग्रहप्रदर्शनं न्याय्यम्। चैत्रः पिपठिषति इति सन्नन्तेन चैत्रः स्वपठनमेव इच्छति इत्यर्थः नियततया भासते। पठितुम् इच्छति इति तुमन्तेन स एव अर्थः बोध्यते इति वृत्तिविग्रहयोः समानार्थकत्वं सिद्ध्यति। गमनमिच्छति पठनमिच्छति इति ल्युडन्तेन विग्रहस्वीकारे चैत्रः स्वपठनमेव इच्छति इति अर्थः न नियतया भासते। कदाचित् स्वस्य अथवा परस्य वा गमनमपि इच्छति इत्यर्थस्य सम्भवात्। तथा सति समानकर्तृकत्वाभावात् तु सन्प्रत्ययः न प्रवर्तेत। यथा वा शिष्याः पठन्तु इति इच्छति गुरुः इत्यत्र पठननिरूपितकर्मत्वं शिष्यस्य, इच्छानिरूपितकर्तृत्वं गुरोः। तथा प्रकृतेपि भावल्युडन्तेन विग्रहे क्वचित् समानकर्तृकत्वाभावात् तु सन्प्रत्ययः न प्रवर्तेत। अतः तुमुन्नन्तेनैव विग्रहे समानकर्तृकयोः कर्तृकेषु तुमुनुः इति सूत्रेण समानकर्तृकत्वे तुमुन्विधानात् तु उभयत्र समानकर्तृकत्वम् अस्ति इति कृत्वा तुमुन्नन्तेनैव विग्रहः वक्तुं युक्तम्। अंततः एकशेषवृत्तिः। भगवान् पाणिनिः प्रथमाध्याय द्वितीयपादे दशसूत्रैः एकशेषप्रकरणम् उपदिदेश। प्रत्यर्थं शब्दनिवेशिति न्यायेन एक अनेकस्य अभिधान असंभवात् न एकार्थबोधन अनेक शब्द प्रयोगे प्राप्ति तद्वारणाय एकशेषः आरभ्यते। स्वरूपाणाम् एकशेष एकविभक्तौ इति सूत्रेण विभक्त्यवच्छेदेन यानि स्वरूपाणि तेषाम् एकशेषो विधीयते। अत्र एकविभक्तावधि सारूप्ये उपलक्षणं न तु एकशेषे निमित्तम्। अतएव अनैमित्तिकोऽयमन्तरङ्गः एकशेषः स्मुत्पत्तेः प्रागेव प्रवर्तते इत्युक्तौ प्राचीनैः। ऊर्ध्वो यूनातलक्षणस्यैव विशेषः इति उत्तरसूत्रात् तु एवकारम् अत्र अपकृष्य स्वरूपाण्येव इत्यवधारणतया व्याख्यानात् तु जननीवाचि परिच्छेतृवाचिनोः मातृशब्दयोः भ्यामादौ सारूप्येपि औजसादिषु वैरूप्यात् न तत्र एकशेषः। विभक्तौ इत्युक्तेः हरितवर्णवाचक हरिणी शब्दस्य हरिण्यशब्द प्रकृतिक हरिणी शब्दस्य च एकशेषो भवत्येव। हारितेयः हारिणेयः इति तद्धितप्रयोगे वैरूप्येपि विभक्त्यवच्छेदेन सारूप्यसत्वात् एकशेष अनारंभे तु रामादिप्रातिपदिकानां प्रत्येकं प्रत्येकं विभक्ति स्यात्। तदेव अनेकसुबन्तसत्त्वेन द्वन्द्वस्य प्रवर्तेत। आरंभे तु एकशेषे अनेकसुबन्तविरहात् तु द्वन्द्वस्य न प्राप्तिः।
एतावतैव द्वन्द्वापवादो एकशेषः इति प्रसिद्धव्यवहारः। अत एव द्वन्द्ववतु एकशेषोऽपि सहविवक्षायामेव प्रवर्तते। का नाम सहविवक्षा इति चेत् विशेषेण विशेष्यभावापन्न अनेकस्य युगपदु एकपदार्थसम्बन्धबोधने च सहविवक्षा। द्वन्द्वेपि इतरेतरयोगद्वन्द्वस्यैव अपवादोऽयो न समाहारद्वन्द्वस्य। नपुंसको अनपुंसकेन एकवच्चास्याम् सूत्रेण एकशेषपदानां समाहारे अवृत्तित्वबोधनात्। तस्मात् इतरेतरयोगद्वन्द्वस्य सहविवक्षायामेव प्रवृत्तिरिति तस्य च पदविधित्वेन तदपवादभूत एकशेषस्यापि पदविधित्वात् एकार्धीभावसामर्थ्ये एव एकशेषप्रवृत्तेः निश्चप्रचौ।